श्रीरंग वीर श्रीरंग वीर रघुपुंगव वेद मौली गुरुवेद तेन्द्र करुणा परिणाम बोधम शेषाचले सुचिरपूरित छात्र बृंदम शेषाद्रिनाथ गुरुवर्यमहं प्रपद्ये यस्य वाग्वृत्तिपर्यन्ता इति राध सरस्वती तस्मै वेदान्त गुरवे भूयो भूयो नमो नमः अखिल भुवन जन्म स्थेम भंगादिलीले विनत विविध भूत व्रात रक्षैक दीक्षे स्तुति शिरसि विदीप्ते ब्रह्मणि श्रीनिवासे भवतु मो परस्मिन् शेमुषी भक्तिरूपः सभायै नमः। शास्त्रयोनित्वादिगणं दृश्यते अस्माभिः। अत्र मीमांसकानाम् अभिप्रायं पश्यन् स्मः। मीमांसकाः नैयायिकानाम् एकस्य अनुमानस्य खण्डनं कृतवन्तः, अपरस्य अनुमानस्य खण्डनम् अधुना क्रियते। अनुमानमस्ति, खण्डनात्मकम् अनुमानमस्ति, जगत् उपादानाद्यभिज्ञकर्तृकम् कार्यत्वात् घटवत् इति। उपादानाद्यभिज्ञकर्तृकम् इत्यत्र संशयः जायते। लोके ये ये कर्तारः सन्ति ते सर्वेपि उपादानादि ज्ञानं प्राप्त्यैव कार्यं कुर्वन्ति वा? लोके यत्र कुत्रापि दृष्ट्वा तदेव जगति पक्षीकृत्य न वक्तव्यमस्ति। कुलालः यः वर्तते सः उपादानाद्यभिज्ञकर्तृकः इति कारणात् सः घटं प्रति कर्ता इति चिन्त्यते नैयायिकैः। घटस्य निमित्तकारणभूतः कर्ता अस्ति सः कुलालः इति अङ्गीकुर्वन्ति। तद्वत् उपादानाद्यभिज्ञ कर्तृकत्वरूप ज्ञानम् ईश्वरस्य वर्तते इति कारणात् ईश्वरः जगतः कर्ता इत्युच्यते। यतोहि ईश्वरस्यापि अयं विषयः सङ्गच्छते। उपादानम् उपकरणं सम्प्रदानं प्रयोजनम् इत्यादि रूप ज्ञानम् ईश्वरस्यापि वर्तते इति ते वदन्ति। यथा कुलालस्य वर्तते तथैव ईश्वरस्यापि वर्तते। अतः घटं प्रति कुलालः यथा कर्ता अस्ति तथैव जगतः कर्ता ईश्वरः वर्तते इति उच्यते। इदानीं तत्र सामान्यतया उभयोः अभिमतः वर्तते एव। पूर्वपक्षौ द्वौ स्तः, पूर्वपक्षिणौ द्वौ स्तः, नैयायिकः अपरं मीमांसकः। द्वयोर्मध्ये एव अधुना विचारः। एतावत्पर्यन्तम् अस्माकं प्रवेशः नास्ति अत्र। मीमांसकाः एकं विषयम् उक्तवन्तः, तत्र नैयायिकानाम् अभिप्रायः प्रथमं समुत्पन्नः, तत्र खण्डनं कुर्वन्ति मीमांसकाः अधुना। अनुमानेनापि अङ्गीकर्तुं न शक्यते, अनुमानेनापि निरूपयितुं न शक्यते इति मीमांसकाः प्रतिपादितवन्तः आसन्। सामान्यतो दृष्टम् अनुमानं, विशेषतः दृष्टम् अनुमानम् इति अनुमानं द्वैधीकृत्य उभयोः अनुमानयोः
ईश्वर निरूपणं तावत् न सम्भवति इत्युक्तम्। तत्र नैयायिकाः अनुमानेन ईश्वरः निरूपयितुं शक्यते, जगतः कर्ता इति निरूपयितुं शक्यते इति नैयायिकैः उच्यते। तत्र प्रथमम् अनुमानमासीत् जगत् उपादानाद्यभिज्ञकर्तृकं कार्यत्वात् घटवत्। द्वितीयम् अनुमानमस्ति जगत् अचेतनारब्धं, जगत् एकचेतनाधीनम्, अचेतनारब्धम् अरोगं स्वशरीरं, जगत् एकचेतनाधीनम्। कथं वक्तव्यमस्ति? जगत् एकचेतनाधीनम् अचेतनारब्धत्वात् अरोगस्वशरीरवत् इति द्वितीयम् अनुमानम्। द्वितीयम् अनुमानं पूर्वमेव मीमांसकैः खण्डितम्, तथा वक्तुं न शक्यते इति। पक्षे साध्य विकल स्यात् इति दोषः अपि प्रतिपादितः। एवमेव एकचेतनाधीनत्वे व्यभिचारः अपि प्रदर्शितः। रथशिला महीरुहादिषु व्यभिचारः अपि प्रदर्शितः। इदानीं चेतनमात्र अधीनत्वे सिद्धसाधनसाध्यता इत्यपि उक्तम्। एकचेतनाधीनत्वम् इति मास्तु, एकशब्दं दूरीकृत्य चेतनाधीनत्वम् अन्य खलु तत् एकशब्दं दूरीकृत्य चेतनाधीनत्वम् इति उक्तम्। चेतनमात्र अधीनत्वे अस्माभिरपि तद् अङ्गीक्रियते। चेतनाधीनत्वं केवलचेतनाधीनत्वविषये अस्माकमपि अभिप्रायः वर्तते एव, तत्र कः क्लेशः वर्तते। पूर्वमेव अस्माभिः अङ्गीकृतं, तत् पुनः किमर्थं साध्यते भवद्भिः इत्यतः सिद्धसाध्यता इत्यपि दोषः प्रदर्शितः। इदानीम् उभयवादिसिद्धानां चेतनानां जीवानामेव लाघवेन कर्तृत्व अभ्युपगमः युक्तः। उभयवादी सिद्धानां कर्तृत्व अभ्युपगमः, तत्र द्वयोः पूर्वपक्षिणोः समानः अभिप्रायः एव अत्र वर्तते। उभयवादिसिद्धानां जीवानामेव कर्तृत्व अभ्युपगमे, जीवानामेव जगतः कर्तृत्वस्य अभ्युपगमे लाघवेन युक्तः। तत्र तु लाघवम् अस्ति। किमर्थम् एकचेतनाधीनत्वं चेतनाधीनत्वमेव न सम्भवति इत्यादिकं तु मास्तु, लाघवम् अस्ति तत्र जीवानामेव कर्तृत्वम् इति। यतोहि अन्ये तावत् प्रकृतौ कर्तृत्वं सम्भवति इति उच्यते, प्रकृतेः कर्तृत्वम्। अस्माभिः तथा नोच्यते, जीवानामेव कर्तृत्वम्। नैयायिकानामपि अयम् अभिप्रायः, मीमांसकानामपि अयम् अभिप्रायः, जीवानामेव कर्तृत्वं सम्भवति इत्यत्र। जीवानाम् उपादानादि अनभिज्ञतया कर्तृत्व असम्भवः, अत्र क्लेशः वर्तते। जीवानां कर्तृत्वं सम्भवति इत्यत्र नास्ति संशीतिलेशः, परम् उपादानाद्यभिज्ञकर्तृकत्वं जीवस्य सम्भवति इत्युक्तं खलु। उपादान उपकरण संप्रदान प्रयोजन रूप ज्ञानं प्रयोजनादि ज्ञानम् अपेक्षते। यः कर्ता अस्ति लोके तस्य उपादानादि ज्ञानम् अपेक्षते। ज्ञानं नास्ति चेत् सः कर्ता न भवति इति अभिप्रायः वा? मीमांसकाः नैयायिकान् पृच्छन्ति अधुना
इदानीम् ईदृशं रूपं ज्ञानं यस्य वर्तते तस्यैव कर्तृत्वम् अङ्गीक्रियते उत सर्वेषां कर्तृत्वम् अङ्गीक्रियते। इदानीम् अहमस्मि, अहम् एकस्य कार्यस्य कर्ता भवामि। उपादान उपकरण संप्रदान प्रयोजन अभिज्ञकर्तृकत्वं मयि वर्तते चेदेव कर्ता अहम् इति अङ्गीक्रियते वा? भवताम् अभिप्रायः कः? तद् वक्तव्यम् इति वदन्ति। तत् किं? तद् वक्तव्यमस्ति। जीवानाम् उपादानादि अनभिज्ञतया कर्तृत्व असम्भवः। जीवस्य कर्तृत्वं सम्भवति। उपादानादि इदानीम् ईश्वरं किमर्थम् अङ्गीकुर्वन्ति? एतादृश जीवस्य तादृशं रूपं कर्तृत्वं न सम्भवति इत्यतः जीवम् अङ्गीकुर्वन्ति, ईश्वरम् अङ्गीकुर्वन्ति। सत्यं खलु? घटं निर्मातुं शक्नोति कुलालः, जगत् निर्मातुं न शक्नोति। कुतः? शक्तिसामर्थ्यभावात्। शक्तिर्नास्ति, एवमेव सामर्थ्यमपि नास्ति इत्यतः कुलालस्य जगत्कर्तृत्वं न सम्भवति। तत्र नैयायिकाः कथं वदन्ति? उपादानाद्य अभिज्ञकर्तृकत्वरूप कर्तृकत्वं यस्य सम्भवति तस्यैव कर्तृत्वमपि सम्भवति इति उच्यते। उपादानादि ज्ञानम्, उपादान उपकरण संप्रदान प्रयोजन विशिष्टं ज्ञानं यस्य वर्तते तस्यैव कर्तृत्वं सम्भवति। घटं प्रति कुलालः कर्ता, तद्वत् जगत् प्रति तादृशः कः अस्ति इत्युक्तौ ईश्वरः अस्ति। अतः ईश्वरः कर्ता। नियमस्तु समानमेव। नियमः एवमेव। लोके यथा अयं कर्ता अस्ति तथैव परिपूर्णः ईश्वरः कर्ता अस्ति। कस्य? जगतः इति पश्यन्तु। जीवानाम् उपादानादि अनभिज्ञतया कर्तृत्व असम्भवः। न च सर्वेषामेव चेतनानां पृथिव्यादि उपादान यागादि उपकरण साक्षात्कार सामर्थ्यात्। इदानीं सर्वेषां पश्यन्तु, सर्वेषामेव चेतनानां लोके यः चेतनः अस्ति सर्वेषामेव चेतनानां पृथिव्यादि उपादान यागादि उपकरण साक्षात्कार सामर्थ्यात्। इदानीं भूमिः पृथिवी अप् तेजो वायु आकाशः एवं वक्तव्यमस्ति। आकाश वायु तेजस् अप्पु पृथिवी इति अस्ति। इदानीं घटं प्रति मृत् उपादानकारणम् इत्युच्यते। घटस्य उपादानत्वं मृदः, निमित्तत्वं कुलालस्य। तथैव उपादानं नाम मेटीरियल् कास्। पृथ्वी उपादानमस्ति। कस्य? जगतः उपादानं किम्? जगतः उपादानं पृथ्वी इति वक्तव्यं। पृथ्वी अप्पु तेजसः वायु आकाशः। एवमेव यागादीनाम् उपकरणत्वमस्ति। उपकरणत्वमस्ति खलु? इदानीं कुलालः कर्ता इत्युच्यते। कुलालः कथं कार्यं करोति? उपकरणानि सन्ति, उपादानज्ञानमस्ति। मीमांसकानाम् अभिप्रायः, भवन्तः ईश्वरपर्यन्तं किमर्थं गच्छति?
किमर्थं गच्छन्ति ईश्वरपर्यन्तम्? ईश्वरः किमर्थं? जगत् उपादानाद्यभिज्ञकर्तृकम्। जगतः कर्ता खलु अपेक्षते। किमर्थम् ईश्वरः? ईश्वरः मास्तु। लोकते भक्तिदास स्वामीजी अस्ति, एवमेव श्रीकान्तः वर्तते। द्वयोः कर्तृत्वं कुतः न सम्भवति? न सम्भवति भोः। नैयायिकाः वदन्ति एवं, कुलालः कर्ता, घटं कार्यमस्ति, कार्यं तु कथं सञ्जायते? कुलालस्य उपादानज्ञानमस्ति, एवमेव उपकरणज्ञानमस्ति। उपकरणानि उपयुज्य उपादानं स्वीकृत्य कुलालः घटं निर्माति। तथा किं स्वीकृत्य किम् उपयुज्य सामान्यतया जीवः जगत् निर्माति इति नैयायिकानां प्रश्नः। कुलालस्य उपादानज्ञानं वर्तते, उपकरणज्ञानं वर्तते, अतः कुलालः घटं निर्माति। अवगम्यते वा? जगत् कथं निर्माति जीवः? जगत् निर्मातुम् उपकरणानि कानि? एकस्य जीवस्य तथा ज्ञानमस्ति वा? इदानीं मया जगत् सृज्यते इति स्वीक्रियताम्। उपकरणानि कानि भवन्ति तत्र? अहं जानामि वा सर्वम्? ईदृशं जगत् निर्मातुम् मम ज्ञानमस्ति वा इति नैयायिकानाम् अभिप्रायः। एवं। तत्र मीमांसकाः वदन्ति, भोः, जीवस्यापि इदं ज्ञानं सङ्गच्छते। भवति इदं ज्ञानं जीवस्यापि। कथम् इदं ज्ञानं भवति इत्युक्तौ पश्यन्तु, तत्र उपादानज्ञानमेव खलु अपेक्षते। कुलालस्य यथा घटं प्रति उपादानं मृत् इति ज्ञानं सम्भवति, ज्ञानमस्ति, तथैव सामान्यतः यः जीवः अस्ति तस्यापि इदं ज्ञानं वर्तते। एवं सत्यम्। इदं पृथिवी उपादानमस्ति। उपकरणानि कानि तर्हि? उपकरणानि यागादि उपकरणानि सन्ति। यथा कुलालस्य दण्डचक्रादीनि सन्ति, तथैव यागादीनि उपकरणानि सन्त्येव सामान्यजीवस्य। अतः साक्षात्कार सामर्थ्यात्। अतः जीवस्य उपादानाद्य अभिज्ञकर्तृकत्वं सम्भवत्येव खलु। एवं। सर्वेषामेव चेतनानां पृथिव्यादि उपादान यागाद्य उपकरण साक्षात्कार सामर्थ्यात्। यथा इदानीं पृथिव्यादयः यागादयश्च प्रत्यक्षम् ईक्षन्ते। उपकरणभूत यागादिशक्तिरूप अपूर्वादिशब्दवाच्य अदृष्ट शब्दवाच्य अदृष्ट साक्षात्कार अभावेपि चेतनानां न कर्तृत्व अनुपपत्तिः। पश्यन्तु, यथा इदानीं पृथिव्यादयः यागादयश्च प्रत्यक्षम् ईक्ष्यन्ते। इदानीं पृथिव्यादयः प्रत्यक्षेण दृश्यते। भूमिः दृश्यते खलु। प्रत्यक्ष एव। अथवा यद् दृश्यते तद् भूमिः इत्युच्यते अस्माभिः। ओके, एवं स्वीक्रियताम्। यद् दृश्यते तद् भूमिः। एवम्। आकाशस्य प्रत्यक्षत्वं सम्भवति उत न तत्सर्वं विचारः मास्तु। अस्माभिः अङ्गीक्रियते, अन्ये नाङ्गीक्रियते, तत्सर्वं त्यजन्तु। इदानीं यद् दृश्यते तद् अङ्गीक्रियते अस्माभिः। एवं चिन्त्यताम्। मीमांसकानाम् अयम् अभिप्रायः। यथा इदानीं पृथिव्यादयः यागादयश्च यागाः क्रियन्ते, तत्सर्वम् अस्माभिः दृश्यते। यथा प्रत्यक्षम् ईक्ष्यन्ते, उपकरणभूत यागादिरूप अपूर्वादिशब्दवाच्य अदृष्ट साक्षात्कार अभावेपि एवं प्रश्नः स्यात्। पश्यन्तु, नैयायिकाः
इदानीम् एवं चिन्तयन्ति इति स्वीक्रियताम्। घटं घटं निर्माति कुलालः, उपादानज्ञानम् अस्ति। हाँ, दण्डचक्रादीनि उपयुज्य कार्यमपि करोति कुलालः। एवं। फलं तु प्राप्नोति, फलं तु दृष्टफलमस्ति, कार्यं साफल्यं जातं, कार्यस्य सफलता अस्ति, फलं तु दृष्टफलमस्ति। हाँ, एवम् एक जगत् निर्माणे एकस्य जीवस्य उपादान ज्ञानमस्ति चेदपि, उपकरणज्ञानमस्ति चेदपि फलं दृष्टफलं वा? फलं दृष्टफलं नास्ति। उपकरण इदानीं घटं निर्मातुं शक्तिरस्ति कुलालस्य, हम्म, उपकरणसत्त्वे शक्तिर्भवति। इदानीम् एका शक्तिः अपेक्षते जगन्निर्माणे, एका शक्तिरपेक्षते, सा च शक्तिः अपूर्वशक्तिः। अपूर्वं तु इदानीं न प्राप्यते, कालान्तरे भवति। अपूर्वं कदा भवति? कालान्तरे भवति। इदानीं या शक्तिः घटनिर्माणे अस्ति तदानीमेव प्राप्यते, तत्तु कालान्तरे भवति अपूर्वशक्तिः। अपूर्वशब्देन यत् प्रयुज्यते शक्तिः इति, सा च शक्तिः अदृष्टा भवति। तद् इदानीं साक्षात् कर्तुं न शक्यते वा? इदानीं कर्तुं शक्यते वा? इदानीं साक्षात् कर्तुं न शक्यते। पश्यन्तु, उपकरणभूत यागादिशक्तिरूप अपूर्वादिशब्दवाच्य अदृष्ट साक्षात्कार अभावेपि इदानीं साक्षात् कर्तुं न शक्यते इति चेदपि कर्तृत्व अनुपपत्तिर्न। भवद्भिः यद् उक्तं कर्तृत्व अनुपपत्तिः तथा नास्ति। तादृशरूप शक्तिः इदानीं साक्षात् कर्तुं न शक्यते इति कारणात् कर्तृत्व अनुपपत्तिरिति यद् उक्तं भवद्भिः तन्न। कार्यारम्भस्य तत् साक्षात्कार अनपेक्षणात् एकं कार्यम् आरभतुं तत् साक्षात्कार अनपेक्षणात् अदृष्ट रूपत्वेन विद्यमाना या शक्तिः तस्याः शक्तेः साक्षात्कारः अपेक्षते इति नियमभावात्। इति नियमः नास्ति। तद् अस्ति चेदेव, साक्षात्कारः अस्ति चेदेव कार्यम् आरम्भं कर्तुं शक्यते इति नियमः नास्ति। कार्यारम्भस्य तत् नारायण, कार्यारम्भस्य नाम एकस्य कार्यस्य आरम्भणे तत् साक्षात्कार अनपेक्षणात् उपकरणत्वेन विद्यमाना अदृष्टरूपा शक्तिः तस्याः साक्षात्कार अभावेपि तत्र कार्यारम्भणे क्लेशः नास्ति। कुलालस्य शक्तिर्दृश्यते, अतः कार्यम् आरभते सः इति यथा उच्यते तथैव अत्र वक्तव्यम् इति नियमः नास्ति। नियमः नास्ति। इदानीम् एकः आगत्य मम सविधे वदति मम लैपटॉप किंचित रिपेयर अस्ति, तद् किंचित रिपेयर पश्यतु, क्लियर कृत्वा ददातु, दोषं वारणं कृत्वा ददातु इति वदति। मम तु तत्र ज्ञानमेव नास्ति, शक्तिरपि नास्ति इति स्वीक्रियताम्। तथा वा? मम जिज्ञासया अहं कार्यं करोमि, तथा वा? ददातु
अहं पश्यामि इति सर्वं नेट् इत्यादिकं रिमूव् कृत्वा पश्यामि अहम्। अन्तः किम् अस्ति इत्येव न ज्ञानं नास्ति मम। तदा कार्यं तु आरभते। एकत्र कुलालः शक्तिं प्रदर्श्य कार्यम् आरभते इत्यतः सर्वत्रापि अयमेव नियमः इति न। सा च शक्तिः दृष्टरूपा शक्तिः, इयं शक्तिः अदृष्टरूपा शक्तिः। जगत् निर्माणे शक्तिं प्रदर्श्यैव जगतः निर्माणं कर्तव्यम् इति नियमः अस्ति वा? नास्ति। अवगम्यते वा? आर् यु एबल् टु अण्डर्स्टाण्ड्? शक्तिमत् साक्षात्कारे एव हि कार्यारम्भ यस्। उपयोगी। ओके। एवं। शक्तिमत् साक्षात्कारे एव हि कार्यारम्भ उपयोगी। शक्तेस्तु ज्ञानमात्रमेव उपयुज्यते न साक्षात्कारः। ये शक्तिः प्रदर्शनीया इति न नियमः। हाँ इदानीं लैपटॉप विषये मम ज्ञानं नास्ति। हाँ एवं। अत्र शक्तिः कथं प्रदर्शयितुं शक्नोमि अहं? न शक्य। न शक्यते खलु। न अतः शक्यते। शक्तिमत् साक्षात्कारे एव हि एकस्य कार्यस्य आरम्भने हाँ अ, उपकरणानि कानि कानि अपेक्षन्ते इति ज्ञानमेव भवेत्। हाँ ओके। केचन आगत्य मम सविधे वदन्ति हाँ त्रिभाष्यं पाठयन्तु इति। ओके। इदानीं तस्मिन् विषये अहं जानामि श्रीभाष्यं पुस्तकं कुत्र अस्ति, हाँ किं किं व्याख्यानं मम सविधे वर्तते हाँ इति सर्वमपि दृष्ट्वा अहं वदामि। हाँ एवं। यतोहि तत्र यस। ज्ञानमस्ति। ज्ञानमेव शक्तिः। हाँ एवं एवं एवं। ज्ञानं खलु अपेक्षते। ज्ञान अपेक्षते। ज्ञानम् अन्यत् अपेक्षते। ज्ञानमेव खलु अपेक्षते, अन्यत् किमपि न अपेक्षते। हाँ शक्तिमत् साक्षात्कारे एव हि एकं कार्यम् आरभतुं हाँ साक्षात्कारः नाम शक्तिमत् वस्तु अस्ति इति इदं वस्तु शक्तिमत् भवति। हाँ अतः तद् उपयुज्य कार्यं कुर्मः इति कार्यारम्भ उपयोगी एकस्य कार्यस्य आरम्भनाय हाँ इदम् उपयोगी भवति इति एवं। ज्ञानं भवेत्। ज्ञानं भवेत्। हाँ शक्तेस्तु ज्ञानमात्रमेव। शक्तेस्तु शक्ति नाम कः? अत्र शक्ति नाम का? इदं श- कार्यं मया आरभ्यते, तदर्थम् इदं वस्तु उपयुज्यते। हाँ अ, इदं वस्तु उपयुज्यैव मया इदं कार्यं क्रियते इति ज्ञानम् अपेक्षते। हाँ ज्ञानमात्रमेव उपयुज्यते, न साक्षात्कारः। शक्ति शक्तेः साक्षात्कारः नापेक्षते। कुलालादयः कार्योपकरणभूत दण्डचक्रादिवत् तच्छक्तिमपि साक्षात्कृत्य घटमणिकादिकार्यं न हि आरम्भन्ते। पश्यन्तु, आरभन्ते कुलालादयः। ये लोके कुलालादयः सन्ति, आदिशब्देन कुविन्दः, तक्ष तक्षः, सर्वानपि हाँ स्वीकुर्वन्तु। ओके। कुलालादयः कार्योपकरणभूत दण्डचक्रादिवत् तत्शक्तिमपि साक्षात्कृत्य घटमणिकादिकार्यम् आरभन्ते वा? न। न। हाँ इदानीं कुलालः अस्ति, दण्डं पश्यति, हाँ चक्रं कुत्र अस्ति इति पश्यति। हाँ तद् निर्मातुं शक्तिः कुत्र अस्ति इति पश्यति वा? निर्मातुं शक्तिः कुत्र अस्ति इति दृष्ट्वा सर्वमपि आलोच्य
सर्वमपि साक्षात्कृत्य घटं निर्माति वा? न। कुलालादयः कार्योपकरणभूत दण्डचक्रादिवत् तत्शक्तिमपि साक्षात्कृत्य घटमणिकादिकार्यं न हि आरभन्ते। तथा आरम्भणं करोति वा? कार्यस्य आरम्भः तथा करोति वा? न। इह तु आगमावगत यागादिशक्तिविशेषाणां चेतनानां कार्यारम्भः न अनुपपन्नः। अत्र वक्तुं शक्यते भवतः भवता यः दृष्टान्तः प्रदर्शितः तत्र तथा वक्तुं न शक्यते। परम् अस्माभिः मीमांसकैः यः विषयः प्रतिपादितः तत्र वक्तुं शक्यते। कथं? सा च शक्तिः अस्ति इति अवलोकनं कर्तुं शक्यते। कथम्? आगमेन। भवद्भिः किमुक्तं? प्रत्यक्षेण इत्युक्तम्। आगमेन अवगन्तुं शक्यते। मम शक्तिर्वर्तते वेदोक्तत्वात् आगमावगत शास्त्रेण यत् स्पष्टं ज्ञातम् अवगम्यते खलु? अतएव आरम्भे एव उक्तं बहु क्लिष्टमस्ति इदम् अधिकरणम् इति। तत्तु सूत्रे एव क्लिष्टमस्ति। तत्र त्रिषु अधिकरणेषु जन्माद्यधिकरणं किञ्चित् सुलभमस्ति। तदपि प्रकाशिकायां व्याख्याने काठिन्यं वर्तते तत्रापि। एवं काठिन्य श्रीभाष्य पङ्क्तिविषये तावत् तथा काठिन्यं नास्ति जन्माद्यधिकरणे। परं जन्माद्यधिकरणस्य अपेक्षया शास्त्रोनित्वाधिकरणम् अधिक कठिन क्लिष्टतरम् अस्ति। एवं शास्त्रीयोनित्वाधिकरणस्य अपेक्षया समन्वयाधिकरणं क्लिष्टतमम् अस्ति। क्लिष्टः, क्लिष्टतरः, क्लिष्टतमः। आगमावगत यागादिशक्तिविशेषाणां यागः इत्यादि शक्तिविशेषाणां चेतनानां कार्यारम्भः न अनुपपन्नः। लोकम् उत्पादयितुं, लोकं निर्मातुं शक्तिस्तावत् तस्य वर्तते। अतः जगत् उपादानाद्यभिज्ञकर्तृकं कार्यत्वात् घटवत् इत्यनुमानेन ईश्वरः न निरूपणीयः, जीव एव निरूपणीयः। अतः जीवः जगतः कर्ता इति स्वीक्रियताम्। ईश्वरः मास्तु इति चेत् किञ्च यत् शक्यक्रियं शक्य उपादानतादि विज्ञानञ्च तदेव तद् अभिज्ञकर्तृकं दृष्टम्। महीमहीधर महार्णवादितु अशक्यक्रियम् अशक्य उपादानतादि विज्ञानं चेति न चेतनकर्तृकम्। अतः घटमणिकादि सजातीया शक्यक्रिय शक्य उपादानतादि विज्ञान वस्तुगतमेव कार्यत्वं बुद्धिमत् कर्तृपूर्वकत्व साधने प्रभवति। तदुपरि अयं विशेषः। इदानीं घटं निर्माति कुलालः। नैयायिकानाम् अयम् अभिप्रायः। चिन्त्यताम्। घटं निर्माति कुलालः। कुलालः सम्यक् जानाति उपादानं किम् इति ज्ञानमस्ति। घटं निर्मातुं मृदेव स्वीकरोति। घटं निर्मातुं यत् मृद् अपेक्षते तदेव स्वीकरोति। क्ले इति उच्यते खलु? क्ले एव स्वीकरोति। साइल् स्वीकरोति वा? सैण्ड् स्वीकरोति वा? रिवर् सैण्ड् स्वीकृत्य घटं निर्मातुं शक्यते वा? सामान्यतया यत् साइल् अस्ति तत् स्वीकृत्य शक्यते वा? क्ले एव अपेक्षते। क्ले एव अपेक्षते।
यद्मृत् अपेक्षते इति सः सम्यक् जानाति। एवं। शक्तिमत् उपादानं शक्ति शक्यक्रियम् इदं कर्तुं मया शक्यते इति शक्यक्रियं द्वयम् अपेक्षते खलु। न हि घटार्थी क्षीरं गृह्णाति वा? क्षीरेण किं कर्तुं शक्यते? स्वीट् कर्तुं शक्यते। हाँ। गुलाब जामुन अस्ति, मैदा गृहीत्वा किं कर्तुं शक्यते? गुलाब जामुन कर्तुं शक्यते, अथवा अन्यत् स्वीट् कर्तुं शक्यते। घटार्थी मैदां गृह्णाति इति वक्तुं शक्यते वा? नो चेत् कुलालः अस्ति, सः पाकं करोति इति वक्तुं शक्यते वा? 200 जनानां कृते कुलालः पाकं करोति। अस्मिन् दिने महोत्सवः प्रचलति, कः पचति? कुलालः पचति। ए कुलालः कथं भो पचति? कुलालः घटं निर्माति, कुलालः पाकं करोति वा? शक्यक्रियं शक्य उपादानता इदं विज्ञानद्वयम् अपेक्षते खलु। अतः इदानीं पश्यतु, जगत् उपादानाद्यभिज्ञकर्तृकं कार्यत्वात् घटवत् इति यः यद् यः अनुमानव्यवहारः अनुमानप्रयोगः कृतः, लोकस्य उपादानत्वं किम्? उपकरणत्वं किम्? सम्प्रदानं किम्? प्रयोजनं किम्? इति एतेषां ज्ञानं यस्य वर्तते, तेनैव इदं जगत् सृष्टं स्यात् इति उच्यते। इदानीं कार्यत्वात् इति हेतुः, तत्र जगदिति पक्षः उपादानाद्य अभिज्ञकर्तृकम् इति साध्यं, कार्यत्वात् हेतुः घटवती इति दृष्टान्तः, कुलालवती अथवा घटवती इति दृष्टान्तः। तत्र उपाधिद्वयं वर्तते। एकनिमिष तथैव तिष्ठन्तु। तत्र साधन अव्यापकत्वं खलु। साध्य व्यापकत्वे सति साधन अव्यापकत्वं तदेव खलु उपाधिः। साध्य व्यापकत्वे सति साधन अव्यापकत्वम्। ओके। हाँ। उपाधिर्नाम कः? साध्य व्यापकत्वे सति हाँ। साधन अव्यापकत्वम्। इदानीं साधनं किं? कार्यत्वात् इति अत्र साधनमस्ति। एवं। साध्यं किम्? उपादानाद् अभिज्ञकर्तृकम् इति साध्यम्। इदानीं कर्ता कः? कर्ता जीवः। जीव। सः शरीरं देही अस्ति। देही नाम देहम् अस्मिन् अस्ति इति देही। हाँ। शरीरेण सह वर्तते, हाँ। शरीरमस्ति तस्य, हाँ। सा एकः उपाधिः। तस्य ज्ञानशक्तिस्तावत् अपरिमिता ज्ञानशक्तिः इति न। अपरिमितज्ञानम् अपरिमिता शक्तिर्वर्तते वा? परिमितज्ञानं परिमिता शक्तिरेव वर्तते। अपरिमितज्ञानम् अपरिमिता शक्तिर्नास्ति। अतः द्वितीयं
उपाधिः इति तत्र उपाधिद्वयं प्रदर्श्यते। इदानीं को नाम उपाधिः? साध्यव्यापकत्वे सहि साधन अव्यापकत्वम् उपाधिः। इदानीं यत्र यत्र धूमः तत्र तत्र वह्निः, यत्र वह्निरस्ति तत्र धूमः, यत्र वह्निरस्ति तत्र धूमः भवेत्, यत्र धूमः अस्ति तत्र वह्निर्भवेत्, यत्र यत्र धूमः तत्र तत्र वह्निः, यत्र अनग्निः तत्र निर्धूमः इति उक्तम्। यत्र वह्निर्नास्ति तत्र धूमः इति उपाधिः। आर्द्रेन्द्रसंयोगः उपाधिः इति उक्तं खलु। अस्माभिः इदं सर्वं पठितमेव पूर्वमेव। हा एवम् आर्द्रेन्द्रसंयोगः उपाधिः। उपाधि एव हा। इदानीं वह्निर्न स्यात् धूमः स्यात्, हा, यत्र यत्र धूमः तत्र तत्र वह्निः, वह्निः नास्ति चेदपि धूमः अस्ति, उपाधिः आर्द्रेन्द्रसंयोगः। वह्निः अस्ति धूमः नास्ति अयोगोलके, अयोगोलके वह्निरस्ति धूमः नास्ति। आर्द्रेन्द्रसंयोगे वह्निः नास्ति धूमः अस्ति। उभयविध उपाधिः तत्र प्रदर्शितः। एवमेव कार्यत्वरूप हेतौ उपाधिद्वयं वर्तते, उपाधिद्वयं वर्तते। इदानीं मही महीधर महार्णवादिकम् उक्तम्। क्षितिजल महीधरादौ इति पूर्वमेव प्रदर्शितं, व्यभिचारस्थले प्रदर्शितं खलु। एकचेतनाधीनत्व व्यभिचारस्थले हा एवम् प्रदर्शितं एवम् खलु क्षितिजल हा महीधरादि। हा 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 एवम् इदानीं क्षितिजलधि महीधरादौ हा कार्यत्वम् अस्ति चेदपि हा शरीरविशिष्टजीवस्य जीव हा एवमेव परिमित ज्ञानशक्तिविशिष्टस्य हम्म जीवस्यैव कर्तृत्वम् ओके इत्येव खलु वक्तव्यम्। एवम् इत्येव खलु। इदानीं सा लोके यः जीवः अस्ति तस्य जीवस्य कर्तृत्वं तावत् परिमितरूपकर्तृत्वम्। परिमितरूपकर्तृत्वम् अस्ति इत्यतः परिमितशक्तित्वं परिमितरूपकर्तृत्वम् एवमेव शरीरविशिष्टस्य जीवस्य एतत् सर्वं सम्भवति इत्यतः उपाधिना सह उपाधि इति यः दोषः प्रदर्शितः तस्य दोषः, सः दोषः वर्तते एव इति अत्र उच्यते मीमांसकैः। इदानीं पश्यन्तु, किञ्च यत् शक्यक्रियं शक्य उपादानादिविज्ञानं च तदेव तदभिज्ञकर्तृकं दृष्टम्। मही महीधर महार्णवादि तु अशक्यक्रियम् अशक्य उपादानादि विज्ञानं चेति न चेतनकर्तृकम्। चेतनकर्तृकम् अतः घटमणिकादि सजातीय शक्यक्रिय शक्य उपादानादि विज्ञान वस्तुगतमेव कार्यत्वं बुद्धिमत् कर्तृपूर्वकत्व साधने प्रभवति। किञ्च इतः परं किञ्चित् उच्यते। यत् शक्यक्रियम् इदमेव मया कर्तुं शक्यते इति शक्यक्रियम्। मया किं कर्तुं शक्यते? पाठः पाठयितुं शक्यते, तावदेव। मम मम गृहे एव वदन्ति श्रीकान्तेन किं कर्तुं शक्यते? एकत्र उपविश्य श्रीकान्तेन पाठः पाठयितुं शक्यते। प्रातःकालादारभ्य रात्रौ पर्यन्तम् अ आ इ ई आरभ्य भाष्यपाठादिकं वरेगं भाष्यपाठादिकं पर्यन्तं पाठयितुं शक्यते, तदेव वदन्ति। अन्यथा अहं किमपि न करोमि। प्रातःकाले
सार्धचतुर्वादनादारभ्य रात्रौ अत्यन्तं दशवादनपर्यन्तं पाठः। प्रातःकाले स्नानादिकं समाप्य प्रतिदिने पाठ। भाष्यपाठ भाष्यपाठः। हाँ। सायंकाल कलाशालां गत्वा पुनः आगत्य स्नानादिकं कृत्वा अनुष्ठानादिकं झटिति झटिति समाप्य पाठः। भवतां पाठः एव सायंकाले प्रथमः ओ ओके। 6:30। भवतां समयः 6:30, अतः 6:30 पाठः। अद्य आरभ्य 6:30 एव, यतोहि अन्याः कक्ष्याः भवन्त्येव मध्याह्ने 4:30 टु किञ्चित् क्लिष्टमस्ति, अतः 6:30 भवतु। यत् शक्यक्रियम्, इदं मम शक्यक्रियम्। शक्य उपादानत् यत् कार्यं कर्तुम् इच्छा अस्ति तत्र इदमेव उपादानम् इति उपादानज्ञानं, तदेव शक्य उपादानम्। उपादानादि इत्युक्ते आदिशब्देन उपकरण सम्प्रदान प्रयोजन सर्वं स्वीक्रियताम्। विज्ञानञ्च इदं ज्ञानम् अपेक्षते। अहं घटार्थी अस्मि, मृत् गृह्णामि। अहं पटार्थी अस्मि, तन्तुं गृह्णामि। एवमेव खलु। पटं निर्माति कुविन्दः, तत्र सीवियर्, सः तन्तुः गृह्णाति, तन्तुं गृह्णाति। एवमेव खलु। तदेव तद् अभिज्ञकर्तृकं दृष्टम्। यत् कार्यं कर्तुं यः प्रारभते तत् कार्यं निर्मातुं ज्ञानं तस्य वर्तते इति ज्ञात्वा कार्यं करोति। सामान्ये लोके तथा पश्यामः। महीधर महार्णवादि विषये एकस्य जीवस्य सामान्यविषयो वा तद् शक्यक्रियं वा? अत्र हिल् अस्ति, करुङ्गुळि इति वर्तते, तत्र हिल् वर्तते। मलपालयम् इति अस्ति, तत्पार्श्वे तस्य नाम किं, मलवय्यावूर् इति अस्ति, तत्रापि स्माल् हिल् अस्ति। तत्सर्वं मया निर्मातुं शक्यते? न शक्यते। अस्माकं बीच् वर्तते, बे आफ् बेङ्गाल्, महार्णवम् इत्युक्ते समुद्रं। तद् मया निर्मीयते वा? न। प्रातः अहं समुद्रं निर्माणं कर्तुं प्रयत्नं करिष्यामि इति अहं वदामि। भवन्तः किं चिन्तयन्ति? अयं मूर्खः, इतः परम् अस्य सविधे पाठः एव मास्तु इति वदन्ति। समुद्रं निर्माति इति तद् अशक्यक्रियमस्ति। मही भूमिः, मही नाम भूमि, महीधर नाम मौण्टेन्, गिरिः, महार्णव समुद्रम्, एतत् सर्वमस्ति। एतत् सर्वम् अशक्यक्रियमस्ति। समुद्रनिर्माणे उपादानं किम्? समुद्रनिर्माणे उपकरणानि कानि? यद्यद् लोके अस्माकं गृहे गार्डन् समये यानि वस्तूनि अपेक्षन्ते तत्सर्वं स्वीकृत्य तत्र समुद्रं निर्मीयते वा? उपादानत्वं किम्? उपकरणत्वं किम्? उपकरणं किम्? उपादानं किम्? प्रयोजनं किम् अस्ति? सम्प्रदानं किम् अस्ति? अहं समुद्रं निर्मितवान् भोः, तद् तुभ्यं ददामि, अहं स्वीकरोतु इति चेत् कः स्वीकरोति? दाने फलं किम्? 100 crores समुद्रम् इतः परं बे आफ् बेङ्गाल् भवतामेव इति अहं विक्रयणं कर्तुं शक्नोमि वा? तर्हि उपादान उपकरण सम्प्रदान प्रयोजन ज्ञानं कुत्र अस्ति? तद् अशक्यक्रियमस्ति। इति चेत् अशक्य उपादानादि विज्ञानञ्च इति न चेतनकर्तृकम्। एतत् सर्वं चेतनकर्तृकम् इति वक्तुं शक्यते वा? अतः घटमणिकादि सजातीय शक्यक्रिय शक्य उपादानादि विज्ञान वस्तुगतमेव कार्यत्वं बुद्धिमत् कर्तृपूर्वकत्व साधने प्रभवति। ओ यः बुद्धिमान् अस्ति सः शक्यक्रिये
शक्यक्रियायां प्रभवति, प्रविशति, शक्यक्रियायां प्रविशति। अशक्यक्रियायां कः प्रविशति भोः? अतः घटमणिकादि सजातीय शक्यक्रिय घटः, कुम्भः, मकुटः, शरावादिकं, घटमकुटशरावादिकं कर्तुं कुलालः प्रयत्नं करोति। शक्य उपादानादि विज्ञानं च वस्तुगतमेव। एतत् सर्वं वस्तुगतमस्ति। इदं कार्यं मया कर्तुं शक्यते, इदं कर्तुं न शक्यते। वस्तूनि सन्ति सन्ति चेदपि कार्यः कार्यं तु चलति वा? इदानीं चिन्त्यताम्। ब्रिक्स् वर्तन्ते, शिलाखण्डः, लघु लघु शिलाखण्डः वर्तते, सिमेण्ट् अस्ति, यम् साण्ड् वर्तते, जलमस्ति। मम सविधे 10 जनाः अपि सन्ति, पाठशालायां विद्यार्थिनः 10 सन्ति। तान् सर्वान् स्वीकृत्य वस्तूनि सर्वाण्यपि वर्तन्ते इत्यतः मया गृहं निर्मातुं शक्यते वा? ब्रिक्स् एकम् अहं दृष्टवान्, सः मेस्त्री, सः इंजिनियर् कथं निर्माति इति अहं दृष्टवान्। अतः मामपि स्वप्रवृत्ति तस्मिन् कार्ये प्रवेशयामि इत्युक्तौ अहमपि तस्मिन् कार्ये प्रवेशयिष्यामि इत्युक्तौ भवन्तः किं चिन्तयन्ति? तन्न शक्यते, बुद्धिमान् नास्ति इति चिन्तयति, बुद्धिमान् नास्ति इति। अत्र कार्पेण्टर् अस्ति, मम पार्श्वे एव कार्पेण्टर् वर्तते। प्रतिदिनम् अहं वीथ्यां पश्यन् अस्मि, पश्यन्नेव गच्छामि आगच्छामि। ते सर्वे कार्पेण्टर् कार्यं कुर्वन्ति, सम्यक् कुर्वन्ति। वुड् कार्पेण्टर् वर्तन्ते। गृहस्य पार्श्वे तद्द्वारं स्थापयन्ति खलु, द्वारे चित्रादिकं स्थाप्यन्ते खलु, तत्सर्वं कुर्वन्ति, प्रतिदिनं कुर्वन्ति। तत्प्रभृति मयापि कर्तुं शक्यते वा? तत् प्रतिदिनम् अहं पश्यन्नस्मि। चक्षुरिन्द्रियविषयक ज्ञानमस्ति, चक्षुरिन्द्रियजन्यविषयक ज्ञानमस्ति। प्रत्यक्षेण अहं प्रतिदिनं दृष्टवान्। ज्ञानं न अस्ति एव, प्रतिदिनम् अहं दृष्टवान्। अतः स्वप्रवृत्ति अहमपि तद् वेपन् स्वीकृत्य चित्रं वुड् मध्ये चित्रं निर्मातुं शक्नोमि वा? न शक्नोमि। अतः वस्तुगतमेव बुद्धिमत् कर्तृपूर्वकत्वसाधने प्रयोजनं। यस्य तावत् बुद्धिर्वर्तते, यस्य तावत् अस्य वस्तुनः अयम् उपयोगः। इदं वस्तु अस्ति, इदं वस्तु उपयुज्य इदं कार्यं कर्तुं शक्यते इति ज्ञानमपेक्षा। इति या कर्ता अस्ति तं कर्तारम् उद्दिश्य कार्याणि प्रभवन्ति। एवं ब्रिक्स् सन्ति, साइल् अस्ति, यम् साण्ड् वर्तते, सिमेण्ट् वर्तते, शिलाखण्डाः, लघु लघु शिलाखण्डाः वर्तन्ते, जलमस्ति इत्यतः इंजिनियर् अपेक्षते। तत्र श्रीकान्तस्य किं वा प्रयोजनमस्ति? प्रयोजनमेव नास्ति। धनं दातुं प्रयोजनमस्ति, तावदेव। गृहनिर्माणे श्रीकान्तस्य प्रयोजनं किं? धनं ददाति, यः कार्यं करोति तस्मै धनं ददामि, तावदेव खलु। किञ्च घटादिकार्यम् अनीश्वरेण अल्पज्ञानशक्तिना सशरीरेण परिग्रहवता अनाप्तकामेन निर्मितं दृष्टमिति तथाविधमेव चेतनं कर्तारं साधयन् अयं कार्यत्वहेतुः भवतु। उपाधिः इत्युक्तं खलु पूर्वं, स च उपाधिः अधुना प्रदर्श्यते। ओके। अवगम्यते वा? एतावत्पर्यन्तम् अवगतं खलु? श्वः एव उपाधिः एव। किञ्च घटमणिका घटादिकार्यं, परन्तु 1 hour उपरि जातं खलु, अतः श्वः पश्यामः। प्रतिदिनं 1 hour पश्यामः। पुनः रिपीट् कठिनविषय अद्य। भवन्तः अपि उत्तरालोकनं कर्तव्यं खलु। यत्र अवगमनं न भवति तत्र पृच्छन्तु। ओके।
ओके। इदमेव प्रथमवारं अहं संस्कृतभाषया पाठयन् अस्मि अमुं विषयम्। हाँ। उक्तवान् खलु तमिळ् भाषा चेत् तत्र तावत् चिन्ता नास्ति। अतः यद्यत् ज्ञायते तत्सर्वम् उच्यते। मम हाँ। आचार्याः यत् पाठितवन्तः तत्सर्वम् उच्यते। हाँ। दासेन अत्र विज्ञाप्यते, चिन्ता नास्ति। भवतामपि यत्र सन्देहः अस्ति, हाँ। अवगमनं नास्ति, तत्र पृच्छन्तु उत्तरालोकनं कृत्वा। ओके।